ॐ नमो भगवते वासुदेवाय। द्वितीयस्कन्धः अथ चतुर्थोऽध्यायः। सूत उवाच वैयासकेरिदिवजस्तत्त्वनिश्चयमात्मनः उपधार्य मतिं कृष्णे औतरेयः सदिं व्यथात् आत्मजाया सुदागार पशुद्रविणबन्धुषु राज्ये चाविकले नित्यम् विरूढां ममतां जगौ पप्रच्छ चेममेवार्थं यन्मां पृच्छद सत्तमाः कृष्णानुभावश्रवणे श्रद्दधानो महामनाः संस्थां विज्ञाय संन्यस्य कर्म वर्गिकं च यत् वासुदेवे भगवति आत्मभावं दृढं गतः राजोवाच समीचीनं वजो ब्रह्मन् सर्वज्ञस्य तवानघ तमो विशीरत्ये मह्यं हरे कथयद कथां भूय एव विवित्सामि भगवानात्ममायया यथेदं सृजते विश्वं दुर्विभाव्यमधीश्वरैः यथा गोपायदि विभुर्यदा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुशक्तिः परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेद्भुतकर्मणः दुर्विभाव्य विभावादि कविभिश्चाभिचेष्टितम् यथा गुणांस्तु प्रत्यतेर्युगपत्क्रमशोऽपि वा बिभर्ति भूरि सत्त्वेक कुर्वन् कर्माणि जन्मभिः विजिच्चिकित्सितमेतन्मे ब्रवीतु भगवान् यथा शाब्दे ब्रह्मणि निष्णातः परस्मिश्च भवान् खलु सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः ऋषिकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे शुक उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रिददाय देहिनाम् अन्तर्भवायानुपलक्ष्य वर्त्मने भूयो नमः सद्विजिनिद्रच्छिते सताम् असम्भवायाखिल सत्त्वमूर्तये पुंसां पुनः पारमहंस्यम् आश्रमे व्यवस्थितानां मृदुगदाशुषे नमो समस्ते त्वश्रुभाय सात्वतां विदूरकाष्ठाय मुकुकुयोन्गिनां निरस्तसामान्य दिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यच्छ्रवणं यदर्हणं लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः विचक्षणा यच्च चरणोपसादनात् संगं व्युदः शोभयतोऽन्तरात्मनः विदन्ति हि ब्रह्मगतिं गदक्लमाम् अतस्मै सुभद्रश्रवसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्द्रविदः सुमङ्गलाः क्षेमं न विदन्ति विदा यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः किरातकूणान्द्रपुलन्दपुलस्कसा आभीरगङ्गायवनाखसादयः येन्ये च पापा यदुपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभविष्णवे नमः स एष आत्मात्मवदामधीश्वरम् अस्त्रियीमायो धर्मयस्तपोमयः गदव्यलीकैरजशङ्करादिभिर्वितिर्क्यलिङ्गो भगवान् प्रसीददाम् श्रियः परित्यञ्च पदि प्रजापतिः धियां पदिर्लोकपदिर्धरापतिः पदिर्गदिश्चान्दकविष्णुसात्वदां प्रसीददा मे भगवान् सदां पतिः यदङ्कृभिर्ध्यानसमाधिदौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चैतत्कवयो यथारुजं समे मुकुन्दो भगवान् प्रसीददाम् प्रचोदितायेन पुरा सरस्वतीं विदन्वताजस्य सतीं स्मृतिं हृदीं स्वलक्षणा प्रादुरभूत् किलाश्रितः समे ऋषीणां ऋषभप्रसीददां भूतैर्महद्भीर्य इमा पुरो विभुर्निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् वजासि मे
नमस्तस्मै भगवते वासुदेवाय वेधसे पपुर्ज्ञानमयं सौम्य यन्मुखाम्बुरुहासवम् एतदेवात्मभूराजन् नारदाय विपिप्सते वेदगर्भोऽभ्यदात् साक्षात् अधिदाहकरात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे चतुर्थोऽध्यायः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।